स्वाहा। ओम कुलदेवाय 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 स्वाहा। स्वाहा। ओम कुलदेवाय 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 स्वाहा। यहाँ माथि चढाइदिनुहोस् त्यो फुललाई। अरू यस्तै कुलदेवता जस्तै विशेष मान्ने गरेका अरू देवता छन्, अरू केही मान्ने गर्नु भएको छ भाले कुलदेवता जस्तै अरू छन् अरू। ल कुसको टुक्रा लिनुहोस् हातमा पहिला, भन्नुहोस् न कसलाई हो कुलले मानेका कसलाई कुलदेवतालाई अरू कसले माने भँगेरा अरू के भन्ने हुन्छ नि हो त हातमा लिएर सबैलाई सम्झिनुहोस् ल भाले। सबैलाई कुलले मानेका इष्ट देवता आराध्य देवता प्रीत्यर्थं ब्राह्मणद्वारा चरुवाज्य हवनम अहं कारयिष्ये। छोडिदिनुहोस् त्यसलाई, हातमा फुल लिएर ती सबैलाई सम्झिनुहोस् है। गाउँका बक्कु मान्ने ओम इष्ट देवाय स्वाहा। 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 ओम इष्ट देवाय स्वाहा।